Volume. वक्रतुंड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादः महोदय। हर्ष महोदय, किमपि संशयः अस्ति वा भवती? न महोदय। अस्तु। लिलिखिष and लिलेखिष, both are correct. उभयं आम्, बोत् अपि सम्यक् एव, साधुरूपमेव। धन्यवादः। अत्र अनिट् धातुषु गुणकार्यं न भवति, किन्तु सेट् धातुषु गुणकार्यं भवति। यदा इकारोपदः हलन्त धातौ उपधावर्णः इकारः उकारः ऋकारः अस्ति चेत् तत्र गुणकार्यं भवति। अतः तत्र लिक्, तत्र इकारः उपधावर्णः, अतः गुणकार्यं भवति। लिक् इति सेट् धातुः गुणकार्यं भवति, अतः एव रूपद्वयं। लि लिखति अपि सम्यक् रूपं, गुणकार्यं भवति चेत् लिलेकिषति इति भवति। लिलिकिषति लिलेकिषति द्वयमपि सम्यक् रूपं। तादृशमेव मिल् धातुः अपि। इकारोपदः उकारोपदः ऋकारोपदः अस्ति चेत् तत्र रूपद्वयं भवति। गतसप्ताहे वयं सन्नन्त रूपाणि कानि इति पठितवन्तः। तत्र सन् इति प्रत्ययः एकः सनादि प्रत्ययः। सन् प्रकरणे सनादि प्रकरणे तत्र 12 प्रत्ययाः सन्ति। तेषु एकः प्रत्ययः सन् प्रत्ययः इच्छार्थकं बोधयति। अतः एव तत्र मोक्तुम् इच्छति इत्युक्ते मुमुक्षति इति रूपं भवति। अत्र सन् प्रत्ययः योजयित्वा, केवलं सन् प्रत्ययः इति न, सनादि प्रत्ययः 12 प्रत्ययाः सन्ति। ते सर्वे प्रत्ययाः योजयित्वा नूतन धातुः सिद्ध्यति। धातुपाठे न सन्ति ते धातवः, ये सर्वे अस्माभिः एव निर्माणं कृतम्। अतः ये सर्वे अपि नूतन धातुः। तत्रापि सन् प्रत्ययः योजयित्वा, स इति सन् प्रत्ययः तं योजयित्वा नूतन धातुः सिद्ध्यति। पट् इति धातुः, तस्य सन्नन्त धातुः पिपटिष। तादृशं मुच् इति धातुः, तस्य सन्नन्त धातुः मुमुक्ष। अतः यथा पट् रूपाणि लट् लकार सर्वाणि रूपाणि लकाररूपाणि भवन्ति, तादृशं तत्रापि सर्वाणि लकाररूपाणि भवन्ति। तत्र मुमुक्षति इति लट् लकार प्रथमपुरुष एकवचनस्य रूपम्। इत्युक्ते मोक्तुम् इच्छति इति अर्थः। यथा पठनं करोति इत्युक्ते पठति इति वयं वक्तुं शक्नुमः, तादृशं मोक्तुम् इच्छति इति वयं वक्तुं शक्नुमः। नो चेत् मुमुक्षति इति अपि वक्तुं शक्नुमः। तादृशमेव अन्ये अपि। खादितुम् इच्छति, तत्र पदद्वयम् अस्ति, तस्मिन् स्थाने एकः एव पदमपि वयं प्रयोगं कर्तुं शक्नुमः। सन्नन्त रूपं चिकादिशति। गन्तुम् इच्छति इत्युक्ते जिगमिषति। ये सर्वे अपि नूतन धातुः। मुमुक्ष, चिकादिश, जिगमिष, विवक्ष, ये सर्वे अपि नूतन धातुः। ये नीलवर्णे सन्ति ते सर्वे अपि नूतन धातवः। तस्य लट्लकाररूपमेव मुमुक्ष इत्युक्ते मुमुक्षति, चिकादिश इत्युक्ते चिकादिशति,
जिगमिष इत्युक्ते जिगमिषति। अतः अत्र मोक्तुम् इच्छति इच्छाविषये सूचयति। इच्छार्थकः प्रत्ययः सन् प्रत्ययः। तत् रैमिङ्ग् अस्ति, अतः पश्यन्तु। मोक्तुम् इच्छति मुमुक्षति, खादितुम् इच्छति चिक्कादिशति। यदा अहं खादितुम् इच्छामि इति वदामि चेत् रूपं किं भवति? मोक्तुम् इच्छामि इति अस्ति चेत् चिक्खादिशामि। चिक्कादिशामि, सम्यक्। मोक्तुम् इच्छन्ति मुमुक्षन्ति मुमुक्षन्ति चिक्कादिशन्ति। अतः तत्र इच्छति इत्युक्ते मुमुक्षति, इच्छन्ति इति भवति चेत् मुमुक्षन्ति। तत्र रैमिङ्ग् भवति, रैमिङ्ग् अस्ति। अन्ते किं भवति तत् रूपमेव तत्रापि भवति। मोक्तुम् इच्छामि इत्युक्ते मुमुक्षामि, मोक्तुम् इच्छसि इत्युक्ते मुमुक्षसि। तादृशं लट्लकाररूपाणि तत्र रैमिङ्ग् भवति। क्षम्यतां अतः चिक्कादिशति, तत्र प्रातिपदं चिक्कादिश चिक्कादिश, आम्, ककार अस्ति तत्र। आम्, तत्र दोषः अस्ति। धन्यवादः। धन्यवादः महोदय। चिक्कादिश एव भवति तत्र। तत्रापि अस्ति। अस्तु, अतः चिक्कादिश इति नूतनधातुः भवति। तावदेव इति चिन्तयामि। चिकीर्ष, अस्तु। किमर्थम् एतदेव सेव् न कृतवती वा? किमर्थम्? अन्यत् स्लैड्, तत्रापि अहम्, अस्तु, अनन्तरं करोमि। इदानीम् अतः चिकादिषु चिकादिशवः इति चुः स्लैड् आदौ। अतः तत्र चिकादिश चिकादिशति, तादृशमेव अन्ये सर्वे अपि। जिगमिष, तत्र केवलम् अन्ते अत्र ति योजनीयम्, एकवचने केवलं ति योजनीयं, तत्र इन्ति इति योजनीयम् अन्ते। मुमुक्षन्ति, मुमुक्षति, चिकादिशति, चिकादिशन्ति, एतादृशं रूपाणि सिद्ध्यन्ति। तत्र किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। अस्तु, नास्ति इति चिन्तयामि। तत्रापि एकनिमिषं क्षम्यताम्। अतः आदौ वयं लट्लकाररूपं दृष्टवन्तः। इदानीम् इच्छुः, इच्छुः इति तत्र विशेषणमेव। मोक्तुम् इच्छुः इत्युक्ते मुमुक्षुः। बालकः मुमुक्षुः अस्ति इत्युक्ते कीदृशः बालकः? मुमुक्षुः बालकः, यः मोक्तुम् इच्छति सः बालकः इति अर्थः। अतः मुमुक्षुः इत्युक्ते विशेषणं। यथा चतुरः बालकः, उत्तमः बालकः, तत्र चतुरः उत्तमः इति विशेषणं भवति, तथा मुमुक्षुः बालकः इत्युक्ते मुमुक्षुः इति बालकस्य विशेषणं। तादृशमेव अन्ये अपि। चिकादिषुः बालकः इत्युक्ते बालकस्य विशेषणं चिकादिषुः। यः बालकः खादितुम् इच्छति सः बालकः इति अर्थः।
तादृशमेव सर्वे अपि। अतः मुमुक्षति इत्युक्ते क्रियापदं लट्लकाररूपं, मुमुक्षुः इत्युक्ते विशेषणं। तत्र विशेषणम् इत्युक्ते त्रिषु लङ्गेषु अपि भवति एव। अतः पुल्लिङ्गे मुमुक्षुः, स्त्रीलिङ्गे अपि मुमुक्षुः एव, नपुंसकलिङ्गे मुमुक्षु इति तेषां रूपाणि वयं दृष्टवन्तः। पुल्लिङ्गरूपे कथं भवति रूपाणि? उदाहरणार्थं केवलं वदतु। गुरुशब्दवत् रूपाणि भवन्ति पुल्लिङ्गे। स्त्रीलिङ्गे धेनुशब्दवत् भवति। तदनन्तरं नपुंसकलिङ्गे वयं नपुंसकलिङ्गं न दृष्टवन्तः, किन्तु मधुशब्दवत् भवति। मधुशब्दवत् रूपाणि भवन्ति। किन्तु वयं केवलं पुल्लिङ्गं स्त्रीलिङ्गं जानीमः चेत् पर्याप्तम्। अतः चिन्ता मास्तु नपुंसकलिङ्गविषये। अतः इच्छुः इत्युक्ते विशेषणम् इति अर्थः। मोक्तुम् इच्छुः इत्युक्ते मोक्तुम् इच्छति यः इति अर्थः। तत्र किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। अतः इच्छति लट्, इच्छुः इत्युक्ते विशेषणं। त्रिषु लिङ्गेषु अपि तस्य रूपाणि भवन्ति। भगिनी, स्त्रीलिङ्गे अपि मुमुक्षुः एव वा? विसर्गः अस्ति वा तत्रापि? तत्रापि मुमुक्षुः एव, धेनुः शब्दवत् भवति। अस्तु। नपुंसकलिङ्गे विसर्गः नास्ति, तत्र विसर्गः नास्ति, मधुशब्दवत्। अस्तु अस्तु। गतसप्ताहे एकः प्रश्नः आसीत्, कुत्र कुत्र अभ्यासे द्वित्वं न भवति इति। द्वित्वं भवति, किन्तु तस्य लोपः भवति। तत्र अभ्यासस्य लोपः। द्वित्वं भवति आदौ, तदनन्तरं प्रथमः धातुः, प्रथमः भागः, तस्य लोपः भवति। अतः एव अत्र 4 सूत्राणि सन्ति। तेषु सूत्रेषु वदन्ति के धातवः, केषु धातुषु लोपः भवति, अभ्यासस्य लोपः भवति इति। कोऽपि पठति वा प्रथमसूत्रम्? अहं पठामि। सनि मिमा धुर भल्लभ शक् पत् पदा मच् इस्। अत्र वदतु महोदय। मच मच। अत्र 9 धातवः सन्ति। मी इति धातुः, मा, तदनन्तरं धा धातुः। धातुः किमर्थं तत्र पश्यामि अनन्तरं। तदनन्तरं रब् इति अस्ति, तदनन्तरं लब्, शक्, पत्, पद्, तदनन्तरं मुच् इति धातुः। एकनिमिषं, मुच् इति न, पद् इति धातुः। तावदेव इति चिन्तयामि। एकनिमिषं। तावदेव। अतः मी, मा, धा, रब्, लब्, शक्, पत्, पद्, ये सर्वे धातवः धातुषु तत्र अभ्यासस्य लोपः भवति। तत्र किं भवति इत्युक्ते इकारस्य इस् इत्यस्य आदेशः भवति। तत्र इस् इति अस्ति किल, तत्र यदा सन् प्रत्ययः भवति तदा सन्नन्ते एव केवलम् एतादृशं भवति। सन्नन्ते यदा सन् प्रत्ययः सकारः भवति एषु धातुषु अनन्तरं, तस्मिन् समये इस् इत्यस्य आदेशः भवति।
अतः एव अत्र एकनिमिषं वयं तत्रैव अष्टाध्यायी गत्वा एव केवलं जानन्तु, केवलं ज्ञानार्थमेव, अतः चिन्ता मास्तु, केवलं जानन्तु कथम् एतत् रूपं भवति इति। अत्र द्वित्वं भवति आदौ, दादा इति द्वित्वं भवति, किन्तु तत्र इस् इति आदेशः भवति। तस्मिन् सूत्रे अस्ति किल, इस् इति अस्ति, इस् इत्यस्य आदेशः तत्र भवति। अतः एव द्वितीयधातुः तत्र एव इस् इत्यस्य आदेशः भवति, दा दिस् इति भवति। दा द्वितीयधातुः दा दिस् इति भवति, किन्तु तस्मिन् समये एव यदा इस् इत्यस्य आदेशः भवति तत्र प्रथमः धातुः तस्य लोपः भवति। अतः अग्रिमसोपाने पश्यतु, केवलं दिस् स एव अवशिष्यते, एतस्य लोपः भवति तत्र। यथा एतत् सूत्रं तस्य प्रयोगः भवति तस्मिन् समये कार्यं द्वयं भवति। प्रथमकार्यं इस् इति आदेशः भवति, अतः दा दिस् इति भवति। तदनन्तरं प्रथमधातुः तस्य लोपः अपि तत्र भवति, अतः एव तत्र दिस्। तदनन्तरं तत्र सन्धिकार्यमपि भवति, अतः तत्र सकारस्य स्थाने तकारः इति भवति, अतः दित् इति भवति तत्र। दिस् किमपि अन्यत् अपि विषयः तत्र सन्ति, इदानीं मास्तु, केवलं जानन्तु तत्र दा इति धातुः एतत् सूत्रेण एव तत्र लोपः भवति इति जानन्तु। तादृशमेव अन्येषु धातुषु अपि भवति, अन्येषु धातुषु अपि तादृशमेव, एतस्य सूत्रस्य कारणेन एव तादृशं तत्र इस् इति आदेशः भवति। तदनन्तरं प्रथमधातुः तस्य लोपः अपि तत्र भवति। अतः तत्र दा धातुः लब् शक्, अस्माभिः एतत् ज्ञानं प्राप्तं चेत् पर्याप्तम् इति चिन्तयामि। अतः केवलम् एतेषु नवधातुषु दा धातुः दित्सति, लब् धातुः लिप्सते, तदनन्तरं शक् धातुः शिक्षति। प्रसिद्धधातवः त्रयः धातवः, अतः जानन्तु। तत्र अन्यत् सूत्रं कोऽपि पठति वा? आप नाप धामीत, आप नप धामीत। तत्र त्रयः धातवः सन्ति, आप इति धातुः, तदनन्तरं न्यप् इति धातुः, तदनन्तरं ऋद् इति धातुः। एतेषु धातुषु ईकारादेशः भवति, अतः आ तत्र ईकारादेशः भवति, अतः एव ईप्सति। तत्रापि न्यप् तत्र आदौ ईकारस्य आदेशः भवति, अतः एव न्या नी इति भवति, नीप्सति। तादृशमेव तत्रापि ऋद्, तत्रापि ईकारादेशः, प्रथमः वर्णः तत्र ई आदेशः भवति, अतः एव ईर्त्सति इति भवति। तत्रापि केवलम् आप् धातुः विषये जानन्तु, किमर्थम् आप् ईप्सति इति भवति चेत् तत्र ईकारस्य आदेशः भवति। एतेन सूत्रेण ईकारस्य आदेशः भवति, अतः एव आ स्थाने ई आगच्छति। तदनन्तरं इप् अस्ति एव, सन् प्रत्ययः तिङ् प्रत्ययः योजनीयम्, अतः आप् ईप्सति इति भवति। एतत् सूत्रं कोऽपि पठति वा? दम्भ इच्च। तत्र दम्भ इति एकः एव धातुः अस्ति, तत्रापि इकारादेशः अपि भवति, ईकारादेशः अपि भवति, अतः रूपत्रयम् अस्ति। तत्र आदौ अधिदम्बिषति इति सामान्यतया वयं यथा अभ्यासकार्यं कुर्मः तादृशमेव तत् सिद्ध्यति। तदनन्तरं तत्र
इकारादेशः भवति, अतः दित्सति इति भवति। धी दकारः भवति, तथापि सन्धिकार्यम् अतः एव। अतः दम्ब् तत्र आदौ इकारादेशः भवति इति कारणेन धिप्सति, तदनन्तरम् ईकारादेशः अपि तत्र भवति इति कारणेन अन्यत् रूपमपि अस्ति, दीप्सति इति। अतः रूपाणि त्रीणि रूपाणि सन्ति दम्ब् इति धातु विषये। कोऽपि एतत् सूत्रं पठति वा? मुचो अकर्मकस्य गुणो वा। तत्र मुच् इति धातुः वयं सर्वं जानीमः, मुमुक्षति इति रूपम् अस्ति इति। तत्र गुणकार्यं न भवति, अतः मुमुक्षति इति अस्ति। यदा गुणकार्यं भवति तत्र लोपः भवति, अभ्यासे लोपः भवति। अतः मुच् इति धातुः तत्रापि रूपद्वयमस्ति, मुमुक्षति मोक्षते इति। मुमुक्षति सामान्य अभ्यासकार्याणि कृत्वा रूपं सिद्ध्यति, तत्र मोक्षते तत्र गुणकार्यं भवति, अतः मु मो इति भवति। तदनन्तरं लोपः अपि भवति, एतेन सूत्रेण लोपः अपि भवति, अतः एव मोक्षते। अतः 14 धातवः सन्ति, एतेषु सर्वेषु अपि अभ्यासस्य लोपः भवति इति कारणेन तत्र द्वित्वं न दृश्यते। भगिनी एतद् दित्सति धिप्सति धीप्सति एकमेव धातु वा? एकमेव धातुः, एक दम्ब् इत्येव धातुः, किन्तु तत्र सन्धिकार्यं भवति इति कारणेन तत्र धकारः आदेशः भवति। किमपि अन्यत् सूत्रमपि अस्ति, इदानीं वयं तत्र न प्रविशामः। केवलं जानन्तु तत्र इकारादेशः भवति आदौ, अतः एव दिप्सति, तदनन्तरम् ईकारादेशः भवति, अतः एव दीप्सति इति अस्ति। अस्तु अस्तु, अहं धातुः एव एवं रूपं प्राप्नोति इति चिन्तितवती। एतदपि तादृशमेव। अस्तु भगिनीं धातूनाम् अर्थः कथं जानामि? अत्र केवलं रटनम् और some formula is there? रटनमेव करणीयं महोदय, रटनमेव करणीयम्। धा धातु धित्सति and दम्भ धातु धिप्सति, so पकार agamishyati. पकारः, तत्र पकारः। So that's the clue to remember. Maybe अत्र दम्ब् बकारः अस्ति किल, आम्, तस्मिन् कारणेन वा इति अहं न, किन्तु अहं चिन्तयामि तस्य कारणेन एव एतादृशं भवति इति। तत्र अष्टाध्यायी गत्वा द्रष्टुं शक्नुमः, किन्तु बहवः सोपानानि भवन्ति, अतः एव तत्र क्लेशः किमर्थं न भवतम्। एकनिमिषम्। दिप्सति दम्भ, अत्र तत्रापि बकारस्य एव पकारः भवति करीच इत्यनेन, अतः एव तत्र दिप्सति इति अस्ति। अवगच्छति वा महोदय, हर्ष महोदय? अत्र धातौ एव बकारः अस्ति दम्ब् इति, अतः तस्य एव पकारः इति आदेशः भवति। अतः केवलम् एतेषु धातुषु एव अभ्यासस्य लोपः भवति, द्वित्वं भवति, किन्तु तदनन्तरं तस्य लोपः अपि भवति। अतः दा धातुः जानन्तु, तदनन्तरं लभ्
शक् तत्र आप् धातुः मुच् धातुः वयं जानीमः एतत् रूपमेव स्मरन्तु अभ्यासकार्याणि कृत्वा एतत् रूपं सिद्ध्यति मोक्षते अपि स्मर्तुं शक्नुमः भवन्तः एव चिनोतु किं रूपं स्मर्तव्यम् इति मुमुक्षति वा मोक्षते वा अस्तु किमपि संशयः अस्ति वा तत्र तत्र केवलम् आदेशः भवति इकारादेशः इस् इत्यस्य आदेशः नो चेत् ईकारादेशः तदनन्तरं गुणकार्यमपि अन्तिमसूत्रे तत्र भवति भगिनी एतद् इडागमः एतत् पुनः एकवारं वक्तुं शक्यते वा इकारः इडागमः आगमः एतेषु धातुषु इडागमः न भवति केवलं तत्र सर्वे अपि अनिट् धातवः एव केवलं तत्र पत् धातुः इडागमः तत्र भवति अतः एव पिपतिषति इति रूपमपि अस्ति तत्र इडागमः सर्वदा सेट् धातुषु एव भवति अनिट् धातुषु न भवति इडागमः अतः एव पट् धातुः सेट् धातुः इति कारणेन पिपतिषति इति अस्ति किन्तु न्या धातुः जिज्ञासते इति अस्ति किमर्थं न्या धातुः जिज्ञासते इति अस्ति चेत् तत्र इडागमः न भवति न्या धातुः अभ्यासं कुर्मः वा प्रयत्नं कुर्मः भगिनि विभूति महोदय तदनन्तरं चैत्रा महोदय हर्षा महोदये हरिणी महोदये तदनन्तरं सुब्बलक्ष्मी महोदय प्रयत्नं कुर्वन्तु किमपि साहाय्यम् आवश्यकं चेत् अहं करोमि विभूति महोदय एते पिपठिसवः छत्राः सन्ति पिपठिषवः तस्य एकवचनरूपं किं भवति पिपठिषुः पिपठिषुः गुरुशब्दवत् गुरुः पिपठिषुः तादृशं गुरवः पिपठिषवः सम्यक् चैत्रा महोदय पठितुम् इच्छुः पिपठिषुः पठितुम् इच्छुः पिपठिषुः हर्ष महोदय युवकाः योगमन्दिरं गन्तुम् इच्छवः सो गन्तुं जिगमिषतु जिगमिषुः सो जिगमिषवः युवकाः योगमन्दिरं जिगमिषवः सन्ति सम्यक् हरिणी महोदय हरिणी महोदय अस्ति वा अस्तु विभूति महोदय भवान् प्रयत्नं करोति वा भोक्तुं बुभुक्षुः शिशुः बुभुक्षुः अस्ति शिशुः बुभुक्षुः अस्ति सुब्बलक्ष्मी महोदय भवती प्रयत्नं करोति वा प्रयत्नं करोमि वीरः सेनानायकः योद्धुम् युत्सुः आसीत् सम्यक् युत्सुः आसीत् हरिणी महोदय अस्तु चैत्र महोदय वन्दितुम् इच्छुः
विवन्दिषति विवन्दिषुः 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 तावदेव इति चिन्तयामि। अस्तु, अद्य वयम् अप्रत्ययः कृत् प्रत्ययः अविषये जानीमः। गतसप्ताहे उ विषये ज्ञातवन्तः। इच्छुः, पठितुम् इच्छा, पिपठिषा, भाववाचकपदम् इत्युक्ते डिसैर्। यथा वयं पिपासा अस्मि, नो चेत् बुभुक्षा अस्मि, तादृशं पिपठिषा। अकारः आकारः इति भवति। अत्र पिपट् इति अभ्यासकार्यं कृत्वा सिद्ध्यति। तत्र पट् धातुः सेट् धातुः, अतः इडागमः भवति, इकारः भवति। तदनन्तरं सकारः सन् प्रत्ययः, तत्रापि अकारस्य लोपः भवति। लोपः इति न, किन्तु अकारः गच्छति, अतः सकारः एव तत्र तिष्ठति, अवशिष्यते। तदनन्तरं कृत् प्रत्ययः अकारः योजनीयं, किन्तु तत्र अकारस्य स्थाने आकारादेशः भवति। अतः एव पिपठिषा इति रूपम्। अत्र पिपठिषुः तत्र उ इति कृत् प्रत्ययः वयं योजितवन्तः। तत्र कृत् प्रत्ययः अ, अतः अयोजनीयं, किन्तु तत्रापि अकारस्य स्थाने आकाराः आगच्छति, अतः पिपठिषा। नित्यस्त्रीलिङ्गम्। लता शब्दवत् एतस्य रूपाणि भवन्ति। स्त्रीलिङ्गशब्दः लता आकारान्तशब्दः। तत्र बालकस्य फलरसं पातुम् इच्छा अस्ति। कस्य पातुम् इच्छा अस्ति? बालकस्य पातुम् इच्छा अस्ति। बालकस्य फलरसं पातुम् इच्छा अस्ति। अर्थात् कस्य इति प्रश्नस्य उत्तरमेव तत्र अतः पातुम् इच्छा इति एतत् पूर्वं सर्वदा षष्ठी विभक्ति भवति, सर्वदा षष्ठी भवति तत्र। अतः एव बालकस्य फलरसं पातुम् इच्छा अस्ति। The boy has the desire to drink the juice. So the desire, who has the desire? The boy has the desire. Who? It's not actually whose desire. Whose desire? It's boy's desire. अतः एव बालकस्य फलरसं पातुम् इच्छा अस्ति। बालकस्य फलरसं पिपासा अस्ति। पातुम् इच्छा रूपद्वयमस्ति, तत्र पदद्वयमस्ति, तस्मिन् स्थाने एकमेव पदं भवति। यथा पठितुम् इच्छति पिपठिषति, पठितुम् इच्छुः पिपठिषुः, तादृशं पातुम् इच्छा पिपासा, पठितुम् इच्छा पिपठिषा, भोक्तुम् इच्छा बुभुक्षा, तादृश रूपाणि भवन्ति। शिष्यस्य उत्तरं ज्ञातुम् इच्छा अस्ति। कस्य इति प्रश्नस्य उत्तरं शिष्यस्य। किम् इच्छा? ज्ञातुम् इच्छा। उत्तरं जिज्ञासा अस्ति। शिष्यस्य जिज्ञासा अस्ति। शिष्यस्य उत्तरं जिज्ञासा अस्ति। जनानां बुभुक्षा, जनानां बुभुक्षा अस्ति। भोक्तुम् इच्छा बुभुक्षा। अत्र पिपठिषा इति लता शब्दवत् रूपाणि भवन्ति। अतः पठितुम् इच्छति इत्युक्ते क्रियापदं, तत्र लट्लकाररूपं, प्रथमपुरुषे एकवचनं। पठितुम् इच्छुः इत्युक्ते कर्तृपदं, तत्र पिपठिषुः इति विशेषणं भवति। कर्तृपदं विशेषणमपि। पठितुम् इच्छा इत्युक्ते पिपठिषा भाववाचकपदं। केवलं यथा हङ्ग्री, तर्स्टी, तादृशं डिसैर्। बुभुक्षा, पिपासा, तादृशं इच्छा इत्यपि
पातुम् इच्छा इत्युक्ते पिपासा, ज्ञातुम् इच्छा इत्युक्ते जिज्ञासा. We are specifying what desire. केवलं डिसैर् इत्युक्ते इच्छा, किन्तु तस्य इच्छा का? पातुम् इच्छा, ज्ञातुम् इच्छा, भोक्तुम् इच्छा. So we are specifying what they desire for, whose desire, what they desire for. अस्तु, किमपि संशयः अस्ति वा तत्र? अतः तत्र भेदः कः इति जानन्तु. क्रियापदं पिपठिषति इति क्रियापदं लट् रूपं, पिपठिषुः इति विशेषणं भवति. पुल्लिङ्गे त्रिषु विशेषणं, यत्रापि विशेषणम् इति अस्ति चेत् तत्र सर्वेषु अपि त्रिषु लिङ्गेषु भवति एव. शत्रुप्रत्ययः तत्रापि त्रिषु लिङ्गेषु भवति, विशेषणमेव शत्रुप्रत्ययः. तवतु अपि तादृशमेव, अत एव त्रिषु लिङ्गेषु भवति. तव्यत्, अनियत् सर्वे अपि विशेषणं भवति. तादृशं तत्र पिपठिषुः अपि विशेषणम्, अतः त्रिषु लिङ्गेषु अपि भवति. पिपठिषा इति भाववाचकपदं, जस्ट् तस्य रूपं लता शब्दवत् भवति. भगिनी, भाववाचकं पदं नाम कर्ता अभिहिता एव खलु? कर्तामेव सूचयति खलु कः कर्ता इति? Who is thirsty? कर्तृपदं भाववाचकपदं तयोर्मध्ये भेदं किमस्ति? किम् अस्ति इत्युक्ते तत्र विशेषणं, तत्र पिपठिषु इत्युक्ते विशेषणं भवति तत्र, किन्तु तत्र विशेषणं नास्ति. इट् जस्ट् indicates what is the desire. अस्तु. अतः लता शब्दवत् तस्य रूपाणि भवन्ति. पिपठिषा, पिपठिषे, पिपठिषाः, एतादृशं तस्य रूपाणि. उदाहरणं, छात्रः जिज्ञासया पठति इत्युक्ते इच्छा, ज्ञातुम् इच्छया पठति इति अर्थः. The student with the desire to learn, like that it means. सैनिकाः जिगीषया युध्यन्ते, जेतुम् इच्छया, with the desire to fight, to win. With the desire to win, they are fighting. Sainikaha, soldiers are fighting with the desire to win. Chhatranam pipatisham nyatva acharyah nitaram tushtah. Atrapi the acharya, by looking at the students' desire to learn, to study, he is very pleased. He feels very happy. भगिनी, अहम अध्यात्म ज्ञानम जिज्ञासया संस्कृतं पठामि. Is it correct? अहम जिज्ञासया संस्कृतं पठामि. अहम अध्यात्म ज्ञानम जिज्ञासया संस्कृतं पठामि. अहम अध्यात्म ज्ञानम जिज्ञासया, तत्र षष्ठी भवति, जिज्ञासया पूर्वं. ज्ञानस्य, अध्यात्म ज्ञानस्य जिज्ञासया संस्कृतं पठामि. सम्यक्. भगिनी, जिज्ञासा इति तृतीयरूपम् अस्ति खलु, तृतीयाविभक्ति? तृतीयाविभक्ति एकवचनं. यथा लता लतया, तादृशं जिज्ञासा जिज्ञासया, जिगीषा जिगीषया, पिपठिषा पिपठिषां, लता लतां. द्वितीयाविभक्ति. कर्तरि प्रयोगे एव वाक्यं भवति वा तत्र?
छात्रः जिज्ञासया पठति। साधु अस्ति वा? छात्रः जिज्ञासया पठति, तदपि भवति एव। कर्तरिरूपमेव। नो चेत् स्पष्टं भवितव्यं चेत् छात्रः पाठस्य जिज्ञासया पठति, तत्र स्पष्टं भवति, तत्र षष्ठी भवति इति कारणेन। अतः छात्रः पाठस्य जिज्ञासया पठति। अतः सर्वदा तत्र षष्ठी भवति इति स्मरन्तु। किमर्थं चेत् we are saying like whose desire it is, whose desire, अतः तत्र षष्ठी भवति। अस्तु, तत्रापि तादृशम् एव, यथा तत्र सर्व रूपं लता शब्दवत् भवति, अतः मोक्तुम् इच्छा इत्युक्ते मुमुक्षा, रैमिङ्ग् भवति तत्रापि। यथा मोक्तुम् इच्छति, मुमुक्षति, तत्रापि मोक्तुम् इच्छा इत्युक्ते मुमुक्षा, खादितुम् इच्छा चिकादिशा, तत् रैमिङ्ग् भवति, रैमिङ्ग् अस्ति। गन्तुम् इच्छा जिगमिषा। यथा लता शब्दवत् लता इति प्रातिपदिकं भवति, तादृशं तत्रापि मुमुक्षा इति प्रातिपदिकं। चिकादिशा, मुमुक्षा, जिगमिषा, विवक्षा सर्वे अपि प्रातिपदिकं। प्रथमा विभक्ति एकवचनं रूपं ये सर्वे अपि। तत्र प्रथमपुरुष इति अस्ति, अहम् अनन्तरं परिवर्तनं करोमि। तस्य बहुवचनं यथा लता लताः, तादृशं मुमुक्षा मुमुक्षाः इत्युक्ते मोक्तुम् इच्छाः। अतः तत्र रैमिङ्ग् अस्ति इति स्मरन्तु। इच्छाः, मुमुक्षाः, खादितुम् इच्छाः, चिकादिशाः, तादृशं तत्र सर्वेषु रूपेषु अपि तादृशं भवति। राम रामो रामाः। राम रामो रामः तत्र न, लता शब्दवत् नित्यस्त्रीलिङ्गं। लता शब्दवत् लता लते लताः। तत्र द्वितीया विभक्ति बहुवचनमपि लताः एव भवति। लता लते लताः, लतां लते लताः। अतः प्रथमा विभक्ति बहुवचनमपि लताः, द्वितीया विभक्ति बहुवचनमपि लताः। लता शब्दवत् भवति, नित्यस्त्रीलिङ्गम्। इदानीम् अभ्यासं कुर्मः वा? अत्र इच्छति, इच्छुः, इच्छा रूपाणि, त्रीणि रूपाणि अपि वक्तव्यम्। कस्य अवसरः, नो चेत् कस्याः? अस्तु, भवान् वदति वा? अस्तु, तस्य रूपं लट्लकाररूपं किं, विशेषणरूपं किं, तस्य नामपदं किं? चिक्रीडिषति, चिक्रीडिषति, चिक्रीडिषु, चिक्रीडिषुः, चिक्रीडिषा, चिक्रीडिषा। अत्र लट् रूपं जानन्ति चेत् एतत् रूपद्वयमपि सरलः भवति। अत्र शति इति अस्ति, शास्थाने शुः, शास्थाने शा, ति त्यजतु, चिक्रीडिषुः, चिक्रीडिषा, तादृशं स्मरन्तु। अतः लट् रूपं जानन्ति चेत् विशेषणरूपमपि सरलः भवति, नामपदरूपमपि सरलः भवति। इच्छुः, इच्छा सरलं भवति। कठिनविषयं भवति सरल कृत्वा
पाठयति सरलं कृत्वा वदति। अस्तु धन्यवादः महोदय। हर्ष महोदय भवती प्रयत्नं करोति वा? धाव, so दिधाविष्यति, धावितुम् इच्छुः, दिधाविषुः, धावितुम् इच्छा, दिधाविषा। सम्यक्, धावितुम् इच्छा दिधाविषा। धन्यवादः। धन्यवादः महोदय। चैत्रा महोदय। मिमेलिषति, मिमेलिषु, मिमेलिषा। तत्र रूपद्वयमपि मिमेलिषति सम्यक्। मिमिलिषति नो चेत् मिमेलिषति किमपि। मिमिलिषति इत्युक्ते किं महोदय? चैत्रा महोदय। मेलितुम् इच्छुः, मिमेलिषुः, मेलितुम् इच्छा, मिमेलिषा। मेलितुम् इच्छा, सम्यक्। मेलितुम् means meeting somebody. आम्। भ्वादिगणधातुः वा भगिनि? मिल् धातुः न, भ्वादिगणः न, तत्र गुणकार्यं न भवति किल। भ्वादिगणे गुणकार्यं भवति, मिलति इति तस्य लट्लकाररूपम्। अतः तुदादिगणे यथा लिखति, क्षिपति तादृशं मिलति अपि तुदादिगणे। तुदादि तत्र गुणकार्यं न भवति इति कारणेन। सुब्बलक्ष्मी महोदय। महोदय, लिख धातुः लिलिकिषति, लिलिकिषुः, लिलिकिषा। लेखितुम् इच्छति, लेखितुम् इच्छुः विशेषणं, लेखितुम् इच्छा भाववाचकम्। सम्यक्, धन्यवादः। हरिणी महोदय। हरिणी महोदय भवती अस्ति वा? अस्तु महोदय, अहमेव दर्शितवती। भवान् वदति वा? चिखादिशति, चिखादिषुः, चिखादिशा। इत्युक्ते चिखादिशति इत्युक्ते खादितुम् इच्छति, खादितुम् इच्छुः, खादितुम् इच्छा। सम्यक्। हर्ष महोदय। गम् धातुः गन्तुम् इच्छति, जी गमिष्यति, गन्तुम् इच्छुः, जी गमिषुः, गन्तुम् इच्छा, जी गमिषा। सम्यक्। चैत्र महोदय। पातुम् इच्छति, पिपासति, पिपासति, and पातुम् इच्छुः, पिपासुः, पातुम् इच्छा, पिपासा। आकारान्तधातुः अत्र, अतः षत्वं न भवति। आकारान्तधातुषु, यजन्तधातुषु तत्र इडागमः नास्ति, इकारः तत्र नास्ति। अतः सकारात् पूर्वं केवलम् आकारः अस्ति, अतः एव तत्र षत्वं न भवति।
सुब्बलक्ष्मी महोदय। ज्ञा धातुः ज्ञातुम् इच्छति जिज्ञासते जिज्ञासते। ज्ञातुम् इच्छुः जिज्ञासुः ज्ञातुम् इच्छा जिज्ञासा। सम्यक्। हरिणी महोदय अस्ति वा? विभूति महोदय। मुच् मुच् मुक् मुक् मुच् इत्युक्ते लिबरेशन्। मोक्षं मोक्षम् इच्छति मोक्षम् इच्छति मुमुक्षति मोक्षम् इच्छुः मुमुक्षुः मोक्षम् इच्छा मुमुक्षा। सम्यक्, धन्यवादः। हर्ष महोदय। युद्ध धातुः सो युद्धुम् इच्छति युयुत्सति युयुत्सते आत्मनेपदी योद्धुम् इच्छुः युयुत्सुः योद्धुम् इच्छा युयुत्सा। सम्यक्। चैत्र महोदय। श्रोतुम् इच्छति शुश्रूषति श्रोतुम् इच्छुः शुश्रूषुः श्रोतुम् इच्छा शुश्रूषा। सम्यक्। सुब्बलक्ष्मी महोदय। दृश्यधातुः द्रष्टुम् इच्छति दिदृक्षते द्रष्टुम् इच्छुः दिदृक्षुः द्रष्टुम् इच्छा दिदृक्षा। सम्यक्। अतः भगिनी शुश्रूषते वा शुश्रूषति वा आत्मनेपदीरूपमेव वा? आत्मनेपदीरूपमेव। त्रयः धातवः यद्यपि तस्य रूपं परस्मैपदी इति भवति, यथा तत्र न्या धातुः जानाति इति भवति, किन्तु तत्र जिज्ञासते आत्मनेपदीरूपं। तादृशं श्रु धातुः शृणोति, किन्तु तत्र शुश्रूषते। तादृशं दृश् धातुः पश्यति, किन्तु तत्र दिदृक्षते। त्रयः धातवः यद्यपि तस्य रूपं परस्मैपदीरूपं सामान्य लट्लकाररूपे, तत्र सन्नन्ते आत्मनेपदीरूपम् अपवादः। सामान्यतया सामान्य लट्लकाररूपं परस्मैपदी अस्ति चेत् तत्र सन्नन्ते अपि परस्मैपदी एव भवति। आत्मनेपदी अस्ति चेत् आत्मनेपदी एव भवति। किन्तु ये त्रयः धातवः न्या धातुः श्रु धातुः दृश् धातुः त्रयः अपि अपवादः, अतः तत्र आत्मनेपदीरूपं भवति सन्नन्ते। ज्ञासते शृणुते दृश्यते शुश्रूषते दिदृक्षते। जिज्ञासते शुश्रूषते दिदृक्षते। दृश्। हरिणी महोदय। अस्तु, विभूति महोदय। दातुम् इच्छति दिदासति। वयं दृष्टवन्तः किल अभ्यासस्य लोपः। अतः दकारः एकवारमेव भवति तत्र। दित्सते दित्सते
ददाति, दित् अतः तत्रापि परस्मैपदी एव। दित् सति। दित्सति हा, दित्सति दित्सति, दित्सति। दातुम् इच्छुः दित्सु दित्सुः दित्सुः। दातुम् इच्छा दित्सा सम्यक्। हर्ष महोदय। लोप लभ धातुः is a special, right? So lipsate, लाभि लब्धुम् लब्धुम् इच्छति। इच्छति, लिप्सते, लब्धुम् इच्छुः, लिप्सुः, लब्धुम् इच्छा, लिप्सा। अस्तु, सम्यक्। चैत्रा महोदय। कर्तुम् इच्छति चिकीर्षति, कर्तुम् इच्छुः चिकीर्षा, कर्तुम् इच्छा चिकीर्षा। कर्तुम् इच्छुः चिकीर्षुः चिकीर्षुः चिकीर्षुः। चिकीर्षुः। सम्यक्। सुब्बलक्ष्मी महोदय। भुज् धातुः भोक्तुम् इच्छति बुभुक्षति, भोक्तुम् इच्छुः बुभुक्षुः, भोक्तुम् इच्छा बुभुक्षा। हा, सम्यक्। धन्यवादः। धन्यवादः। विभूति महोदय। शक् शक्तुम् इच्छति शक् शक् अर्थ किम्? शक्तुम् इच्छति इत्युक्ते केपेबल्, ऐ केन् डू इट्। ओके ओके ओके। शक्नुम् इच्छति तत्रापि द्वित्वं न भवति, ऐ मीन् द्वित्वं भवति, किन्तु अभ्यासस्य लोपः भवति। शिक्षति। हा, शिक्षति। शक्नुम् इच्छुः शिक्षुः, शक्नुम् इच्छा शिक्षा। शिक्षति। शकारः एकवारमेव तत्रापि भवति। यथा दा धातुः, लब् धातुः, तादृशं शक् धातुः तत्रापि एकवारमेव दृश्यते शकारः। तत्र कार्यं किमपि कष्टकरं नास्ति। तत्र शक् इति अस्ति किल, तत्र ककारः अस्ति, तदनन्तरं सकारः भवति, सकारात् पूर्वं ककारः अस्ति इति कारणेन शक्त्वं भवति, अतः एव क्ष। शिक्षति, तिङ् प्रत्ययः योजयित्वा शिक्षति। तत्र दोषः अस्ति, क्षम्यताम्। शिक्षुः एव। धन्यवादः महोदय। शिक्षुः। अस्तु, हर्ष महोदय। आप धातु आप्तुम् इच्छति, इप्सति, आप्तुम् इच्छुः इप्सुः, आप्तुम् इच्छा इप्सा। ईप्सा। तत्र आकारस्य स्थाने ईकारादेशः भवति इति कारणेन। अस्तु, धन्यवादः। सम्यक्। तावदेव इति चिन्तयामि अभ्यासकार्यं। क्षम्यताम्।
किन्तु तत्र एक्सेल् शीट् अहं न पूरितवती, अनन्तरम् अहं शेर् करोमि। तत्र अतः आकारान्तधातुः पश्यन्ति चेत् तस्य लिट्लकाररूपं जानन्ति चेत् एतत् सर्वं सरलः भवति। तत्र केवलं यकारं त्यक्तव्यम्। अतः पिपासति, केवलं तत्र पासति इति, पास्यति तत्र पासति यकारं त्यक्त्वा। अभ्यासकार्यं वयं जानीमः एव, अतः एव पि इति अस्ति। तादृशमेव अन्ये सर्वे अपि। अतः आकारान्त धातौ षत्वं न भवति, तत्र सकारः एव भवति। ऋट्लकाररूपं जानन्ति चेत् यकारं त्यजतु, तदनन्तरम् अभ्यासकार्याणि पि इति भवति, द्वयमपि योजयित्वा पिपासति। तदनन्तरं तत्र ऋट्लकाररूपं जानन्ति चेदपि किमपि प्रयोजनं नास्ति। किमर्थं चेत् तत्र गुणकार्यं भवति, नेष्यति इति भवति। ऋट्लकारे सर्वेषु धातुषु गुणकार्यं भवति, किन्तु तत्र सन्नन्ते केवलं सेट् धातुषु एव गुणकार्यं भवति। नीट् धातुः नी धातुः तत्र गुणकार्यं न भवति, अतः नी एव तिष्ठति। अभ्यासं कार्यं कुर्वन्ति चेत् सम्यक् वयं जानीमः। अतः नी धातुः अभ्यासकार्यं कुर्वन्तु, नो चेत् रटनं कुर्वन्तु। ये सर्वाणि रूपाणि, नो चेत् रटनं कुर्वन्तु। तत्र सर्वे अपि सेट् धातुः, अतः निश्चयं तत्र इडागमः भवति एव। अतः एव पठिष्यति, खादी, वदी, चली, ये सर्वे अपि सेट् धातुः सर्वे अपि, अतः तत्र इडागमः भवति। तत्र अहं केवलम् एकं रूपम् एव लिखितवती, अनन्तरं योजयामि। लिलिकिषति अपि सम्यक् एव, मिमिलिषति अपि सम्यक् एव। तत्र ये सर्वे अनिट् धातवः, किन्तु तत्र रूपमपि विशेषरूपमेव भवति ये सर्वेषु धातुषु अपि। दा धातुः दित्सति, जी धातुः जिगीषति, श्रू धातुः शुश्रूषते, कृ धातुः चिकीर्षति, स्वीकृ स्विकीर्षति, दृश् दिदृक्षते, हन् जिघांसति, हन् धातुः जिघांसति इति भवति। तादृशं सर्वे अपि अहम् अनन्तरं पूरयामि, तदनन्तरं शेर् अपि करोमि। अतः लट् रूपं जानन्ति चेत् अनन्तरं कृदन्तरूपं सरलं भवति। तत्र केवलं ति त्यजतु, सकारः स स्थाने सुः, स स्थाने सा, कृदन्तरूपेषु तादृशं भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु। अत्र सेट् धातुः अनिट् धातुः जानन्तु। किमर्थं चेत् केवलं सन्नन्तेन तत्र तवतु रूपे अपि उपयोगं भवति तत्रापि। अतः सेट् धातुः इति अस्ति चेत् तत्र इतवान् इतवान् इति सर्वत्र भवति सेट् धातुषु, किन्तु अनिट् धातुषु तादृशं नास्ति। अनिट् धातुषु वयं पश्यामः चेत् तत्र ग्रा धातुः, नो चेत् दृश् धातुः, तत्र दर्शितवान् इति अस्ति। तत्र इकारः तत्र न, दृश् धातुः दृष्टवान् इति भवति, क्षम्यतां, तत्र दर्शितवान् इति अस्ति। दृश् धातुः तत्र दृष्टवान्, अत्र इडागमः नास्ति, दृष्टवान्, टवान् इति अस्ति। तादृशमपि अन्ये धातुषु अपि तादृशमेव। अनिट् धातुः किम् इति जानन्तु, तदनन्तरं तस्य रूपं किं भवति तवतु रूपे इति जानन्तु, अवगन्तुं शक्नुमः। किमर्थं श्रू धातुः श्रुतवान् इति अस्ति, किमर्थं स्मृ धातुः स्मृतवान्, तत्र इडागमः न दृश्यते। किमर्थं दा धातुः किमर्थं दत्तवान् इति अस्ति, तत्सर्वम् इडागमः कारणेन अपि केषुचित् धातुषु तादृशं किञ्चित् अन्यत् रूपं भवति। दण्डितवान्, तत्र किञ्चित् तत्र लट् यति इति अस्ति चेत् तत्र तवतु रूपे यकारं न दृश्यते।
ये सर्वे अपि चुरादिगणस्य धातुः तत्र रच् धातुः गणधातुः दण्ड् धातुः तत् अतः यकारः सामान्य लट्लकाररूपे अस्ति चेत् तत्र तवतु रूपे यकारं न दृश्यते तादृशं तत्र पैटर्न् अस्ति वयं लिखामः चेत् अवगन्तुं शक्नुमः किमर्थम् एतादृशं रूपम् अस्ति इति भगिनी दर्शितवान् अपि तवतु रूपमेव किन्तु तस्य धातुः दर्शनम् इति भवति शोयिङ्ग् इति अर्थे भवति चुरादिगणस्य वा भगिनी दर्शयति दर्शयति चुरादिगण इति एव चिन्तयामि निच् प्रयोगः नास्ति वा तत्र दर्शयति इत्युक्ते दर्शयति तत्र निच् प्रयोगः अस्ति दर्शयति अयति इति अस्ति निच् प्रयोगः एव निजन्तमेव अत्र दृश् धातुः एव इति चिन्तयामि अतः तस्य निच् रूपं दर्शयति दृश् धातुः बादिगणस्य धातुः अतः किमपि संशयः अस्ति वा संशयः अस्ति चेत् पृच्छन्तु तावदेव सन्नन्तविषये तावदेव अग्रिमसप्ताहे निजन्तं विषये वयं पठामः किन्तु अहम् एकं परीक्षामपि दातुम् इच्छामि कदा इति केवलं सन्नन्तविषये मल्टिपल् चाय्स् क्वेश्चन् तादृशमेव भवति टेस्ट् अहं तत्र गूगल् क्लास् रूम् मध्ये स्थापयिष्यामि गूगल् फार्म् भवति गूगल् क्लास् रूम् मध्ये गूगल् फार्म् रूपेण एव भवति टेस्ट् तत्र अहं स्थापयिष्यामि 2 weeks time so whenever you get time you can take the test तादृशम् महोदय गूगल् फार्म् इत्युक्ते कुत्र द्रष्टव्यं मया गूगल् क्लास् रूम् तत्र गूगल् क्लास् रूम् मध्ये अहं लिङ्क् न जानामि चिन्ता मास्तु महोदय गूगल् क्लास् रूम् अहं योजयिष्यामि तदनन्तरं जीमेल् मध्ये अहं तत्र लिङ्क् प्रेषयिष्यामि अस्तु धन्यवादः अतः सर्वे अपि परीक्षा विषये किञ्चित् प्रयत्नं कुर्वन्तु केवलं तत्र किमपि अङ्कान् विषये चिन्ता मास्तु केवलं प्रयत्नं कुर्वन्तु तावदेव भवत्या इतोपि कति कक्षाः स्वीक्रियते भगिनी कक्षा फेब्रवरी मास पर्यन्तं भवति इति चिन्तयामि कक्षा निजन्तम् अस्ति तदनन्तरं नत्वं छन्दस् अपि सन्ति ससूत्रेण छन्दः वा भगिनी 4 एव अहं पाठयिष्यामि 4 तत्र कोविदा पुस्तके भवती कोविदा परीक्षा लेखितुं लिखितवती भगिनी कोविदा परीक्षा समाप्तवती वा अस्तु अस्तु मया दीयते कदा भगिनी जान्युवरी मासे फेब्रवरी मासे भविष्यति फेब्रवरी भविष्यति मेबी फेब्रुवरी फर्स्ट वीक आई डोंट नो अन्तिम भानुवासरे 4th भानुवासरे भविष्यति